अथा सेव्यस्थलम् गुरुवाक्यामृता स्वादात् गुरुवाक्यामृता स्वादात् प्राप्त बोधमः प्राप्त शुश्रूषुरेव सर्वेषां शुश्रूषुरेव सर्वेषां सेव्यत्वात् सेव्य उच्यते सेव्यत्वात् सेव्य उच्यते गुरुपदिष्टे विज्ञाने गुरुपदिष्टे विज्ञानं गते चेतसि स्थिरताङ्गते साक्षात्कृतशिवः शिष्यो साक्षात्कृतशिवः शिष्यो गुरुवत् पूज्यते सदा गुरुवत् पूज्यते सदा नानादाधिक्य नानादादित्य गुरो सम्पत्तिः गुरोर्यस्मादुपस्थिता गुरोर्यस्मादुपस्थिता तस्माद् ज्ञानागमाक्षिष्यो तस्माद् ज्ञानागमाक्षिष्यो गुरुवत् पूज्यतां रजेत् <slime> शिवोऽहमिति भावस्य शिवोऽहमिति भावस्य नैरन्तर्याद् विशेषतः शिवभावे समुत्पन्ने शिवभावे समुत् पन्मे शिववत्पूज्य एव सः शिववत्पूज्य एव सः विषया सप्तचित्तोऽपि विषया सप्त विषया सङ्गवर्जितः विषया सङ्गवर्जितः शिव भावयुतो योगी शिव भावयुतो योगी सेव्यः शिव इवापरः सेव्यः मुक्तः संशयपाशतः स्थिरमना बोधे च मुक्तिप्रदे मुक्तः संशयपाशतः स्थिरमना बोधे च मुक्तिप्रदे मोहां देहभृतां दृशा विघटयन् मूलं महासंस्मृते मोहं देहभृता मृषां विघटयन् मूलं महासंस्कृतेः सत्तानन्दचिदात्मके निरुपमे शैवे परस्मिन् पदे सत्तानन्दचिदात्मके निरुपमे शैवे परस्मिन् पदे लीनात्मा क्षयित प्रपञ्च विभवो योगी जनै सेव्यते लीनात्मा क्षयित प्रपञ्च विभवो योगी जनैः सेव्यते इति सेव्यस्थलम् ॐ तत्सदिति ॐ तत्सदिति श्रीशिवगीतेषु श्री शिवगीतेषु सिद्धान्तागमेषु सिद्धान्तागमेषु शिवाद्वैतविद्यायाम् शिवाद्वैतविद्यायाम् शिवयोगशास्त्रे शिवयोगशास्त्रे श्रीरेणुकागस्त्यसंवादे श्रीरेणुकागस्त्य संवादे वीरशैव धर्मनिर्णये वीरशैव धर्म निर्णये श्रीशिवयोगी शिवाचार्य विरचिते श्रीशिवयोगी शिवाचार्य विरचिते श्रीसिद्धान्तशिखामणौ श्रीसिद्धान्तशिखामणौ लिङ्गस्थलान्तर्गतप्रसादिस्थले लिङ्गस्थलान्तर्गतप्रसादिस्थले कायानुग्रहादि कायानुग्रहादि नवविधस्थल प्रसङ्गो नाम नवविधस्थलप्रसङ्गो नाम सप्तदश परिच्छेदः सप्तदश परिच्छेदः